देवस्य द्वादशविधप्रथमे स्विनोर्बाहुभ्यां पूष्णोरस्ताभ्यां पंचदेवतां ध्यायामि आवाहयामि आसनार्थमक्षतां समर्पयामि पादयोपाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि भूर्भुवस्वः स्नापयामि स्नानानन्तरम् आचमनीयं समर्पयामि वस्त्रार्थम् अक्षतां समर्पयामि उपवीतार्थम् अक्षतां समर्पयामि आभरणार्थे अक्षतां समर्पयामि अलङ्करणार्थे गन्धान् धारयामि गन्धस्योपरि अक्षतां समर्पयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि ओम ईशानाय नमः ओम तत्पुरुषाय नमः ओम अघोराय नमः ओम वामदेवाय नमः ओम सद्योजाताय नमः ओम व्योमव्यापिने नमः ओम पंचदेवताभ्यो नमः नानाविध परिमलपत्रपुष्पाणि समर्पयामि धूपदीपार्थम् अक्षतां समर्पयामि पंचदेवताभ्यो नमः कदलीफलमिदाभागं निवेदयामि ताम्बूलं समर्पयामि धर्मं ओम सद्योजातं प्रपद्यामि सद्योजाताय नमो नमः भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा दिवो मे अस्तु सदा दिवो अमृतस्य पूर्णान्तां मुकुलां विचक्ष्यते पादकं षड्ढोदर्न इला विवत्से येन पञ्चदो उतवा षड्डामणसोदक्लुब्धाः तगुं षड्ढोदारमृतिभिः कल्पमानं मूलमन्त्रं च विद्वा पंचदेवताभ्यो नमः सर्वोपचारान् समर्पयामि तीर्थं गृहप्रीति हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुण्यफलदम् अतः शान्तिं प्रियश्च मे अस्या देवदेवोत्तमस्या देवता सार्वभौमस्या त्रिविधिक्लाण्डकोटिब्रह्माण्डनायकस्य श्री शिवकामसुन्दरी समेत श्रीमन्नटेश्वरस्य विवाहोत्सव कर्म आरंभ मुहूर्त लग्नापेक्षे आदित्यादीनां नवानां ग्रहाणां आनुकूलिता सिद्ध्यर्थं शुभ एकादशस्थान फल सिद्ध्यर्थं आदित्य नवग्रह देवता प्रीतिं कामयमानस्तुभ्यमहं सम्प्रदते ఇప్పుడు కలశ పూజ చేస్తారు. आवाहयामि आसनार्थम् अक्षतां समर्पयामि पाद्योपाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि भूर्भुवस्वः स्नापयामि स्नानानन्तरम् आचमनीयं समर्पयामि वस्त्रविभेदार्थम् समर्पयामि ओम ब्रह्मादिभ्यो नमः इंद्रादिभ्यो नमः यमादिभ्यो नमः वरुणादिभ्यो नमः सोमादिभ्यो नमः नानाविध परिमलपत्रपुष्पाणि समर्पयामि कदलीफलानि निवेदयामि नमस्यामि सर्वकाम फलप्रदान कुर्वन्तु सफलं कर्म कुर्वन्तु सततं शुभम् स्वस्ति न इंद्रो वृद्धस्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षरिण्यमेः स्वस्ति न बृहस्पतिर्दधातु इंद्रादिभ्यो नमः यं बीजावावः ओम योऽस्य गौठ्य जगदपार्थिवस्यैकयिद्वसि यमं भङ्ग्यस्रवोगा यो राजानपरोद्यः यमं गायभङ्गस्य वो यो राजानपरोद्यः यमादिभ्यो नमः यं बीजावावः सकर्मन्त्रेण चतुष्टीम् तत्वायामि ब्रह्मणा वन्दमानदासास्ते यजमानो विर्भिः अहेडमानो वरुणेह बोधृणं समानागि प्रमोषे वरुणादिभ्यो नमः यं बीजावावः सकर्मन्त्रेण द्विस्तूष्णीम् सोमो धेनुगं सोमोर्वन्दमासो सोमो वीरं कर्मण्यं ददातु साधन्यं विदत्यगं सवेयं विदश्रवणं यो ददातु तस्मै सोमादिभ्यो नमः यं बीजावावः सकर्मन्त्रेण द्विस्तूष्णीम्
அடுத்து இதில் தேங்காய் வச்சு ஆவாகனம் பண்ணு. ஓம்